నీరాజనం సమర్పయామి. శ్రీ వెంకటరమణ గోవింద మంత్రపుష్పం యోపాపుష్పం వేద పుష్పవాన్ ప్రజావాన్ పుష్పవాన్ భవతి చంద్రమా. మంత్రం కొంచెం చెప్పాలి కదా. పుష్పం పెట్టుకోండి. మందరం అంత పూలు ఇచ్చారు అందరికీ. అపాం పుష్పం వేద పుష్పవాన్ ప్రజావాన్ పుష్పవాన్ భవతి చంద్రమామా అపాం పుష్పం పుష్పవాన్ ప్రజావాన్ పుష్పవాన్ భవతి ఏవం వేద యోపామాయతనం వేద అయతనవాన్ భవతి. అగ్నిర్వా అపామాయతనం అయతనవాన్ భవతి. వాయుర్వా అపామాయతనం అయతనవాన్ భవతి. असौ वै तपन्नपामायतनम् आयतनवान् भवति. चन्द्रमा वा अपामायतनम् आयतनवान् भवति. नक्षत्राणि वा अपामायतनम् आयतनवान् भवति. पर्जन्यो वा अपामायतनम् आयतनवान् भवति. संवत्सरो वा अपामायतनम् आयतनवान् भवति. एवं वेद यो स्वनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठति. राजाधिराजाय प्रसन्नसाहिने नमो वयं वै इष्टवनाय कुर्महे. समे कामां कामकामाय मृत्युं कामेश्वरो वै इष्टमनो ददातु. कुबेराय वैश्रवणाय महाराजाय नमः. ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दंसि प्रचोदयात्. नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्. महादेवीति विद्महे विष्णुपत्नीश धीमहि तन्नो लक्ष्मी प्रचोदयात्. सर्वमङ्गलमा।